अथ श्रीवासुपूज्यजिनस्तुतिः। शिवासुपूज्योऽभ्युदयक्रियासु त्वं वासुपूज्यस्त्रिदशेन्द्रपूज्यः मयापि पूज्योऽल्पधिया मुनीन्द्र। दीपार्चिषा किं तपनो न पूज्यः न पूजयार्थस्त्वयि न निन्दयानाथ विवान्तवैरे। तथापि ते पुण्यगुणस्मृतिर्न पुनातु चित्तं दुरिताञ्जनेभ्यो। पूज्यं जिनं त्वार्चयतो जनस्य सावद्यलेशो बहुपुण्यराशौ। दोषाय नालं कणिकाविशस्य न दूषिकाशीतशिवाम्बुराशौ। यद्वस्तु बाह्यं गुणदोषसूतेर्निमित्तमभ्यन्तरमूलहेतो अध्यात्मवृत्तस्य तदङ्गभूत मभ्यन्तरं केवलमप्यलं ते। बाह्येतरोपाधिसमग्रतेयं कार्येषु ते द्रव्यगतः स्वभाव। नैवान्यथा मोक्षविधिश्च पुंसः तेनाभिवन्द्यस्त्वं ऋषिर्बुधानाम्। तेनाभिवन्द्यस्त्वं ऋषिर्बुधानाम्। तेनाभिवन्द्यस्त्वं ऋषिर्बुधानाम्।